ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहमस्मि राजकुमार मिश्रः। अहं साम्प्रतं राष्ट्रीयसंस्कृतसंस्थानेन सञ्चालिते हरियाणा संस्कृतविद्यापीठे हरियाणास्थे सहायकाचार्यपदे कार्यरतोऽस्मि। अहमद्य भवतां समेषां पुरस्तात् काव्यप्रकाशस्य तत्र द्वितीयोल्लासस्य तत्र द्वितीयं पाठं पाठयामि। एतस्य द्वितीयपाठस्य नाम वर्तते वाचकस्वरूपविमर्शः। सर्वप्रथमं मम्मटेन शब्दस्य त्रयः प्रकाराः प्रतिपादिताः। एतान् शब्दस्य प्रकारान् भवन्तः इतः पूर्ववर्तिनि पाठे पठितवन्तः। मम्मटः सर्वप्रथमं शब्दस्य यः प्रथमः प्रकारः वर्तते वाचकः, पुनश्च द्वितीयः प्रकारः वर्तते लाक्षणिकः, तृतीयः प्रकारः वर्तते व्यञ्जकश्च। इत्थमेव यावन्तः शब्दाः वर्तन्ते त्रिप्रकारकाः इमे वाचक लाक्षणिक व्यञ्जक भेदाः, तेषां शब्दानां त्रिप्रकारकाः अर्थाः अपि भवन्ति। ते च अर्थाः वाच्य लक्ष्य व्यङ्ग्यरूपाः वर्तन्ते। इतः पूर्ववर्तिनि पाठे एतान् शब्दप्रकारान् एतान् अर्थप्रकारान् च निरूपितवान् भवन्तश्च पठितवन्तः। शब्दस्य कश्चन चतुर्थोऽपि प्रकारः वर्तते अथवा अर्थस्य कश्चन चतुर्थोऽपि प्रकारः वर्तते तात्पर्यार्थः। अमुं तात्पर्यार्थं बोधयितुं मम्मटः सर्वप्रथमं मीमांसकस्य तत्र कुमारिलभट्टस्य प्रसिद्धम् अभिहितान्वयवादं स्फोरयति प्रकटयति वा। तदनु मम्मटः तावत् कुमारिलभट्टस्य यः शिष्यः वर्तते प्रभाकरः तस्य अन्विताभिधानवादमपि प्रकटयति। इत्थं निरूप्य मम्मटः तावत् पूर्ववर्तिनि पाठे अर्थस्य व्यञ्जकतामपि साधितवान्। वाक्यार्थे कथं तावत् अर्थव्यञ्जकता भवति, लक्ष्यार्थे कथं तावत् अर्थव्यञ्जकता भवति, पुनश्च व्यङ्ग्यार्थे व्यङ्ग्ये वा कथं व्यञ्जकता भवति इति भवन्तः त्रिभिः उदाहरणैः ज्ञातवन्तः। इदानीं मम्मटस्य शब्दप्रकारेषु यः प्रथमः प्रकारः वर्तते वाचकाख्यः, तस्य वाचकस्य स्वरूपं किं भवितुमर्हति। अतः मम्मटः साम्प्रतं प्रस्तूयमानपाठेन वाचकशब्दस्य स्वरूपं प्रकटयति। स्याद्वाचको लाक्षणिकः शब्दोऽत्र व्यञ्जकस्त्रिधा इति कथयित्वा, अर्थात् वाचकः शब्दः साक्षात् संकेतितम् अर्थम् अभिधत्ते। अयं संकेतितः कः? संकेतितः अर्थात् संकेतग्रहेण प्राप्तः यः अर्थः, अर्थात् संकेतग्रहेण अर्थस्य तावत् निश्चयः क्रियते यत् अस्य शब्दस्य अयम् अर्थः। अयं संकेतः कथं जायते? अत्र अस्माकं शास्त्रे विविधाः उपायाः दर्शिताः वर्तन्ते। शब्दस्वरूप अर्थात् वाचकस्वरूप निरूपणानन्तरं भवन्तः संकेतग्रहोपायान् प्रस्तूयमानेन अनेन पाठेन ज्ञास्यन्ति। सर्वप्रथमं मम्मटः वदति शब्दस्य प्रथमः यः प्रकारः वर्तते वाचकाख्यः। वाचकाख्यस्य शब्दस्य मम्मटः स्वरूपं लक्षयति। मम्मटः ब्रूते साक्षात् संकेतितं योऽर्थम् अभिधत्ते स वाचकः। यः शब्दः साक्षात् संकेतितम् अव्यवधानेन गृहीतसंकेतम् अर्थं जात्यादिरूपम् अभिधत्ते सः शब्दो वाचकः इत्युच्यते। अभिधत्ते प्रतिपादयति इत्यर्थः, न तु अभिधया प्रतिपादयति इति। लोकव्यवहारे संकेतग्रहं विना शब्दस्य अर्थप्रतीतेः अभावात् संकेतसहायतया एव शब्दः अर्थविशेषं प्रतिपादयति इति सिद्धान्तोऽयं निश्चीयते। अतो यस्य शब्दस्य यस्मिन् अर्थे अव्यवधानपूर्वकं संकेतग्रहो जायते सः शब्दः तस्य अर्थस्य वाचको भवति। अयं हि संकेतग्रहः कथं जायते इत्यस्य उपायज्ञानम् अत्यन्तम् आवश्यकम्। अतो भवतां पुरस्तात् पूर्वं संकेतग्रहोपायः स्थाप्यते। संकेतग्रहस्य उपायः कः इति भवन्तः प्रथमं जानन्तु। लोकव्यवहारे संकेतग्रहः कथं भवति इति भवद्भिः पूर्वस्मिन् पाठे आंशिकतया पठितं। तत्र भवन्तः अनेकेषु संकेतग्रहप्रकारेषु व्यवहारद्वारा जायमानसंकेतग्रहोपायं ज्ञातवन्तः आसन्। स एव लोकव्यवहारद्वारा जायमानसंकेतस्य विषयः सारांशरूपेण उपन्यस्यते। भवतां विषयावगमने यथा दृढता स्यात्। कश्चन अबोधः पदपदार्थज्ञानरहितो बालकः पितुः समक्षं तिष्ठति तर्हि पिता तत्रस्थमिव स्वज्येष्ठं पुत्रं किमपि आनेतुं दिशति।
यथा गाम आनय इति। ज्येष्ठः पुत्रः स्वपितुर्वाक्यश्रवणानन्तरं तद्वत् आचरितुं बहिर्गच्छति। कालान्तरे गाम् आनयति। तत्रस्थः सः शिशुः स्वज्येष्ठं भ्रातरं तादृशम् आचरन्तं पश्यति। स न गोपदार्थं जानाति न च आनयपदार्थमेव। कालान्तरेण पिता पुनरपि स्वज्येष्ठं पुत्रं वदति जलम् आनय। ज्येष्ठः पुत्रः जलमानीय ददाति। इदानीं सः बालकः आनयपदं वारद्वयं श्रुतवान्। इदानीं सः पूर्ववाक्यस्य वर्तमानवाक्यस्य च अर्थावबोधने समर्थो जातः। आनयपदस्य संकेतं सः आहरणरूपे अर्थे करोति। वारद्वयं भिन्न भिन्न संगतौ प्रयुक्तत्वात्। गोपदस्य अर्थं च शासनादिमन्तं पशुविशेषं च करोति। तथैव जलपदस्य अर्थं च तरलपदार्थे पयसि इति रूपे अर्थे संकेतं करोति। इयमेव क्रिया संकेतग्रहस्य आवापोद्वाप प्रक्रिया इति नाम्ना ख्याप्यते। संकेतग्रहस्य प्रधानं साधनं लोकव्यवहारः एव, परन्तु संकेतग्रहस्य केचन एतदतिरिक्ताः अपि उपायाः सन्ति, यथा शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्याद्व्यवहारतश्च वाक्यस्य शेषात् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धाः। अर्थात संकेतग्रहस्य इमानि अधोलिखितानि साधनानि सन्ति, यथा व्याकरणद्वारा संकेतग्रह, उपमानद्वारा संकेतग्रह, कोशद्वारा संकेतग्रह, आप्तवाक्यद्वारा संकेतग्रह, व्यवहारद्वारा संकेतग्रह, वाक्यशेष द्वारा संकेतग्रह, व्याख्या द्वारा संकेतग्रह, सिद्ध ज्ञात पद द्वारा संकेतग्रह। इदानीं भवतां पुरस्तात् एतेषां संकेतग्रहोपायानां व्याख्यानं भवतां विषयस्य अस्य सम्यक् अधिगमनाय अपेक्षते इति धिया संकेतग्रहोपायाः व्याख्यायन्ते। व्याकरणद्वारा संकेतग्रहज्ञानं बालः सामान्यरूपेण गृहे एव स्वपरिवारमध्ये लोकव्यवहारमर्यादया कतिपयानां शब्दानाम् अस्मिन् अर्थे प्रयोगः इति आवापोद्वाप क्रियया संकेतग्रहं करोति। तथापि तस्य ज्ञानं पूर्णं न भवति। एतदर्थमेव शिक्षालये स पठितुं प्रेष्यते कुटुम्बीजनैः। तत्र व्याकरणं विषयानन्तरं च अधीते। विद्यालयं प्राप्य सः भू सत्तायाम् इति धातुं पठति। यतो हि गृहे एतस्य धातोः प्रयोगः केनापि न कृतः, न वा एतस्य धातोः प्रकृतिप्रत्ययविभागविषये केनापि सः पाठितः एव। अतो बालकस्य कृते अयं भूधातुः सर्वथा अश्रुतः, किन्तु तस्य ज्ञानं व्याकरणेन वर्धते। इत्थमेव साधकतमं करणम् इत्यादि सूत्रेण करणादिपदस्य ज्ञानं व्याकरणेन कर्तुं प्रभवति सः। उपमानद्वारा संकेतग्रहज्ञानं भवति। अतः कथं ज्ञानं भवति भवन्तः तावत् जानन्तु। संकेतग्रहे उपमानमपि एकं साधनं वर्तते। यदि कोऽपि जनः गोपदार्थं जानाति किन्तु गवयं न जानाति तर्हि तस्य ज्ञानम् उपमानविधिना सम्भवति। यथा गौस्तथा गवयः। इत्थमेव कोऽपि जनः रामं जानाति कृष्णं च न जानाति तर्हि कृष्णं स कथं जानीयात् इति प्रश्नः। तर्हि तस्य कृते एतादृशज्ञानाय उपमानमिव साधनं वर्तते। उपमानद्वारा केवलं रामदर्शनाधारेण कृष्णमपि ज्ञातुं प्रभवति, यथा रामस्तथा कृष्णः इति विधिना। कोशद्वारा संकेतग्रहज्ञानं भवति। कथं ज्ञानं भवति इति भवन्तः जानन्तु। अस्माकं संस्कृतसाहित्ये अनेके कोशग्रन्थाः सन्ति, येषु एकस्य शब्दस्य अनेके पर्यायाः उल्लिखिताः वर्तन्ते। कोऽपि जनः कस्यापि शब्दस्य सम्पूर्णरूपेण पर्यायं न जानाति, अथवा हरिपदस्य विष्णुपरकम् अर्थं जानानः कपिपरम् अर्थं च अजानानः बालकं यदा वृक्षे बहवः हरयः उच्छलन्ति इति वाक्यं शृणोति तदा सः हरिपदस्य कः अर्थः इति ज्ञाने असमर्थो भवति। तदा सः कोशग्रन्थं परामृशति। तदा सः ज्ञातुं प्रभवति यत् हरिशब्दः एतेषु अर्थेषु प्रयुज्यते। यमानिलेन्द्रार्क विश्रुसिंहांशु वाजिषु सुकाहि कपिभेकेषु हरिर्ना कपिलेत्रिषु। अर्थात हरिपदं 14 अर्थेषु प्रयुज्यते, येषु
कपिपरकोऽपि अर्थः वर्तते। इत्थं सः बालः उक्तवाक्येन प्रयुक्त हरिपदार्थं कपिपरकं करोति। अतः संकेतग्रहे कोशस्य महिमा अत्यन्तं महत्वपूर्णो वरीवर्ति। आर्तद्वारा संकेतग्रह ज्ञानं कथं भवति इति भवन्तः जानन्तु। वृद्धजनानाम् उपदेशादपि बालः नवस्य पदस्य अर्थज्ञाने समर्थो भवति इति एतादृशव्यवहारः जीवने सर्वत्रैव प्रचलितो दृश्यते। व्यवहारद्वारा संकेतग्रह ज्ञानं भवति। कथं भवति इति भवन्तः जानन्तु। व्यवहारद्वारा संकेतग्रह कथं जायते इति विषयकं सिद्धान्तं भवन्तः बहुवारं पठितवन्तः। प्रथमतः भवन्तः प्रथमे पाठे अविहितान्वयवाद प्रकरणे व्यवहारद्वारा संकेतग्रह कथं जायते इति आवापोद्वाद क्रियया ज्ञातवन्तः एव। प्रसंगवतात् पुनरपि अनेन प्रवर्तमान पाठेनापि व्यवहारद्वारा संकेतग्रह ज्ञानं प्राप्तवन्तः। एतदर्थम् इदं प्रकरणम् अधुना न प्रतन्यते। वाक्यशेषद्वारा संकेतग्रह ज्ञानं यवपदस्य आर्याणां मते दीर्घसुख विशेषोऽर्थो भवति, किन्तु म्लेच्छानां मते कंगुः अर्थो भवति। इत्थम् अर्थद्वयस्य बोधकं वर्तते यवपदं। किन्तु यत्र वसन्ते सर्वसस्यानां जायते पत्रसातनं मोदमानाश्च तिष्ठन्ति यवः कणिशशालिनः इति यवपदं श्रवणविषयम् आयाति, तदा यवपदस्य अभिधा शेषाद् वाक्यात् कणिशशालिनः मोदमानाः तिष्ठन्ति इति रूपात् अभिधा दीर्घसुख विशेषे अर्थे नियम्यते। विवृति द्वारा संकेतग्रह ज्ञानम्। विवृतिर्नाम व्याख्या। कदाचित् अस्माकं जीवने एतादृशं पदम् आगच्छति यस्यार्थज्ञाने तस्य व्याख्या आवश्यकी भवति। अनया व्याख्यापि संकेतग्रहो जायते। सिद्ध ज्ञात पद सान्निध्य द्वारा संकेतग्रह ज्ञानम्। अस्माकं समक्षं कदाचित् एतादृशी स्थिति आगच्छति यदा वयम् एतादृशस्य वाक्यस्य श्रवणं कुर्मः यस्मिन् बहूनां पदानाम् अर्थावबोधः भवति, किन्तु तन्मध्ये किमपि एतादृशमपि पदं भवति यस्यार्थः ज्ञातुं न शक्यते, किन्तु तस्यापि अज्ञातस्य पदस्य अर्थः अन्येन ज्ञातार्थपदेन ज्ञातुं शक्यते। एतादृशं ज्ञानं सिद्धपदस्य सान्निध्यतः उत्पद्यते। इत्थं वाचक स्वरूप निरूपण प्रसंगे यत् संकेतितं पदम् उल्लिखितं वर्तते काव्यप्रकाशकारेण तत्र भवता ममटेन तस्यैव विवरणं विस्तरेण भवन्तः पठितवन्तः। संकेतग्रहविधिना यस्य पदस्य यस्मिन् अर्थे संकेतः किं वा संकेतग्रहो जायते सोऽर्थः संकेतितो भवति। इत्थं यः शब्दः साक्षात् संकेतितं अर्थं प्रतिपादयति सः शब्दः वाचको अभिधीयते इति कारिकायाः आशयः। इदानीं ममटो ब्रूते यत् संकेतितः चतुर्विधो भवति। संकेतितः इत्युक्ते संकेतग्रह विषयोऽर्थः चतुर्विधो भवति। संकेतितश्चतुर्भेदो जात्यादिर्जातिरेव वा। प्रस्तुत कारिकायां प्राप्त जात्यादि इति पदस्थ आदिपदेन गुणक्रियायदृच्छानां ग्रहणं जायते। गुणक्रियायदृच्छानाम् उल्लेखात् महाभाष्यकारमतं स्मर्यते। जातिरेव वा इति कथयित्वा मीमांसकानां मतोल्लेखः। इदानीम् एतस्याः कारिकायाः आशयः स्पष्टीक्रियते येन भवताम् अधिगमे सुविधा स्यात्। संकेतितः इत्युक्ते संकेतग्रहविषयोऽर्थः चतुर्भेदो भवति। कथमयं चतुर्विध विभागो वर्तते संकेतग्रहस्य इति दर्श्यते भवतां पुरस्तात्। केचन आचार्याः पूर्वपठितं संकेतग्रहं जातौ भवति इति मन्यन्ते, केचन च केवलं व्यक्तौ मन्यन्ते, केचन च आचार्याः जाति विशिष्ट व्यक्तौ संकेतग्रहं स्वीकुर्वन्ति। यद्यपि सामान्यरूपेण व्यवहारः व्यक्तौ एव भवति इति कारणात् संकेतग्रह व्यक्तौ एव मन्तव्यः, किन्तु व्यक्तौ संकेतग्रह स्वीकारे आनन्त्यदोषस्य व्यभिचारदोषस्य च संभावना जायते। यस्य शब्दस्य यस्मिन् अर्थे संकेतग्रहो भवति तेन शब्देन तस्यैव अर्थस्य उपस्थितिर्भवेत्। संकेतग्रहं विना अर्थप्रतीतिर्न भवति। इत्थं यदि व्यक्तौ संकेतग्रहः मन्यते तर्हि यस्यां व्यक्तौ संकेतग्रहो जातः तेन शब्देन तस्य व्यक्तिविशेषस्यैव उपस्थितिः स्यात्। अन्य व्यक्तीनां प्रतीतये प्रत्येकस्यां व्यक्त्यौ पृथक् पृथक् संकेतग्रह स्वीकारता आवश्यकी भविष्यति। अस्यां स्थितौ एकेन गोपदेन
प्रतीयमानासु समस्तासु गो व्यक्तिषु पृथक पृथक संकेत ग्रह स्वीकारे अनंत शक्तीनां कल्पना कार्या भविष्यति। अयमेव अनंत दोषस्य अभिप्रायः। पुनश्च यदि व्यवहारेण वर्तमानदेशस्य वर्तमानकालस्य च समस्ताः गावः उपस्थातुं शक्नुवन्ति, किन्तु भूतभविष्ययोः देशान्तरस्य कालान्तरस्य वा समस्ताः गावः कथम् उपस्थातुं शक्नुवन्ति? यतो हि तासु अन्यत्र विद्यमानत्वात् संकेतग्रह एव न जातः। अतः व्यक्तौ संकेतग्रहो न मन्तुं शक्यते। आनन्ति दोषानन्तरं विविचार दोष स्वरूपं भवतां समक्षं विवृणोमि। सर्वेषु व्यक्तिपदेषु पृथक पृथक संकेतग्रहस्य व्यवस्थायाः कारणात् आनन्त दोष कल्पना उपस्थिता, किन्तु यदि द्वित्रि व्यक्तिषु एव व्यवहारेण संकेतग्रहो जायते, अन्य व्यक्तीनां बोधः विना संकेतग्रहमेव भवतु, तदा व्यभिचार दोषः। व्यभिचारो नाम नियमोल्लंघनम्। संकेतक द्वारा एव शब्दः अर्थविशेषं प्रत्यायति इति नियमः। यदि गोपदेन समस्तानां गवाम् उपस्थितिः बोधो वा विना संकेतग्रहेणैव भवति, तदा व्यभिचारः। इत्थं व्यक्तौ संकेतक ग्रह स्वीकारे अनंत दोषः व्यभिचार दोषश्च उत्पद्येते। अतो व्यक्तौ संकेतक ग्रहस्य मान्यता नोचिता वर्तते। तथापि व्यक्तौ एव संकेतक ग्रह मन्यते चेत् महाभाष्यकारस्य आदृतं मनम दूषितं भवति। यतो हि महाभाष्यकारः चतुष्टयी शब्दानां प्रवृत्तिः इत्येतादृशं यं शब्द विभागं करोति, सः विभागो बाधितो भवति। महाभाष्यकारः शब्दस्य चातुर्विध्यं प्रपञ्चयति। व्यक्तौ एव संकेतग्रह स्वीकारात् अयं चतुर्धा शब्द विभागो न संभवति। यतः यदा व्यक्तौ संकेतग्रह मन्यते, तदा गौः शुक्लः चलो डित्थ इत्यादि चतुर्भिः पदैः केवलं व्यक्तेः एव बोधो भविष्यति। अतः गौ शब्दः जाति शब्दः शुक्लपदं गुणवाचकं, चलपदं क्रियावाचकं, डित्थः पदं यदृच्छावाचकं च वर्तते। एतादृश चतुर्विध विभागो भवितुं नार्हति व्यक्तौ संकेतग्रह स्वीकारे। अतएव व्यक्तौ संकेतग्रहम् अमत्वा व्यक्तेः चतुर्विध उपाधिषु सह संकेतग्रह मन्तव्यः इत्याकारकः सिद्धान्तः स्थिरो जायते इति कथनमेव आचार्य मम्मटः स्वकाव्य प्रकाशे लिखति। यद्यपि अर्थक्रियाकारितया प्रवृत्ति निवृत्ति योग्या व्यक्तिरेव, तथाप्यानन्त्यात् व्यभिचाराच्च तत्र संकेतः कर्तुं न युज्यते इति गौः शुक्लः चलो डित्थ इत्यादीनां विषय विभागोऽपि न प्राप्नोति इति तदुपाधौ एव संकेतः। उक्तवृत्तेः आशयो यद्यपि पूर्वमेव विस्तरेण प्रकटितः, तथापि मम्मट वृत्तिगतानां पदानां व्याख्यानम् उपस्थाप्यते। मम्मटो वक्ति यद्यपि अर्थरूपिणी या क्रिया सा अर्थक्रिया तस्याः कारितया अर्थक्रियां करोतीति अर्थक्रियाकारी तद्गत धर्मः अर्थक्रियाकारिता तया प्रवृत्ति निमित्ति योग्या व्यक्तिरेव, प्रवृत्तिश्च निवृत्तिश्चेति प्रवृत्ति निमित्ति तयो योग्या प्रवृत्ति निमित्ति योग्या इत्यर्थः। व्यक्तिरेव एवाकारः अन्य विवक्षेदः, अर्थात् जाति न करोति यत् किमपि कार्यं तस्य कार्यस्य साधकः व्यक्तिरेव। तथापि व्यक्तौ संकेतग्रह स्वीकारे आनन्त दोषः व्यभिचार दोषश्च। अतः तत्र व्यक्तौ संकेतः कर्तुं न युज्यते न शक्यते इत्यर्थः। किंच महाभाष्यकारस्य एतादृशकथनेन गौः शुक्लः चलो डित्थ इत्येतादृश विषय विभागोऽपि न संभवति इति कारणात् तदुपादौ एव संकेतग्रह तदुपाधौ इत्यत्र तत्पदेन व्यक्तिः परामृश्यते। अयम् उपाधि द्विविधो भवति। प्रथमः वस्तुधर्मः, द्वितीयः वक्तृ यदृच्छा सन्निवेशितः। एतयोः यः प्रथमः वस्तुधर्माख्यः सोऽपि द्विविधः सिद्धः साध्यश्च, तत्रापि यः सिद्धः सोऽपि द्विविधः पदार्थस्य प्राणपदः विशेषाधान हेतुश्च। व्यक्तेः अयमेव उपाधि प्रकारः भवद्भिः अधोलिखितेन चित्रेणापि अवगन्तुं शक्यते। वस्तुधर्मः वस्तु यदृच्छा सन्निवेशितश्च। सर्वप्रथमम् अयं द्वौ विभागौ। पुनश्च यः वस्तुधर्मः वर्तते सः वस्तुधर्मः द्विविधः सिद्धः साध्यश्च। तत्र यः सिद्धः
सोऽपि दुविधः पदार्थस्य प्राणपदः अविशेषाधान हेतुश्च। पदार्थस्य प्राणपदः जातिरूपः विशेषाधान हेतुश्च गुणरूपः। इमानि पदानि पारिभाषिक पदच्छाया संपृक्तानि सन्ति इति कारणात् इतोपि व्याख्या सापेक्षाणि प्रतिभाति। अतो भवतां सरलतया विषयावबोधनाय एतेषां व्याख्या क्रियते। वस्तुधर्मः, सर्वप्रथमं वस्तुधर्मः वर्तते। अत्र वस्तुधर्मः अस्माभिः तावत् व्याख्यायते। संसारे यत् किमपि वस्तु वर्तते तत् येन केनापि धर्मविशेषेण परिचीयते। यथा मानवेषु वर्तमानो धर्मो नाम मानवत्वं वर्तते। मानवाः स्वान्तर्गत वर्तमान मानवत्वेन धर्मेण सांसारिक अन्य वस्तुभ्यो पृथक्तया परिचीयन्ते। अयं हि मानवस्य मानवत्वधर्मः तस्य अवच्छेदकः न्यायशैल्यां कथ्यते। पशौ रूपिणी वस्तुनि पशुत्वरूपधर्मः तेन सह मानवेभ्यः व्यावर्तते। कथितमपि नीतिशतके धर्मो हि तेषाम् अधिको विशेषो धर्मेण हीनाः पशुभिः समानाः। वक्तृ यदृच्छा सन्निवेशितः। वक्तुः या इच्छा यदृच्छा इति मयूरव्यंसकादिगणे निपात्ये स्वेच्छया इत्यर्थः। तया सन्निवेशितः संकेत संबंधेन तद्धर्मणि स्थापितः इत्यर्थः। अर्थात् यदृच्छा शब्दः बालकाय तत्पितृभिः दत्तो भवति। सा यदृच्छा डित् डवित् चैत्र मैत्र देवदत्त यज्ञदत्तादि नाम रूपा। यदृच्छा शब्दः अत्यन्तं महत्वपूर्णम् उपाधि वर्तते। यदि एकस्य जनस्य द्वौ बालकौ स्यातां तयोः एकतरं पिता विना यदृच्छाम् आवाहयति चेत् द्वौ एव आगच्छतः उताहो न कोऽपि आगच्छति इति। अतः लोकव्यवहार प्रचार प्रसाराय तत्पितृभिः यदृच्छा शब्दः बालक रूपे धर्मिणी सन्निवेश्यते। रामः मोहनः सोहनः अस्यैव यदृच्छा भेदस्य उदाहरणानि सन्ति। धर्मिणी यदृच्छायां सन्निवेशितायां स एव जनः आगच्छति यस्य तत् नाम वर्तते। अतो यदृच्छा शब्द विधानं कल्पितं महाभाष्यकारेण। सिद्धः अयं वस्तुधर्मस्य प्रथमः प्रकारः वर्तते। यस्मिन् कस्मिन्नपि वस्तुनि एकः धर्मः जन्मनैव सिद्धो भवति अतः सिद्धः कथ्यते। साध्यः अयं हि साध्यः क्रियारूपो भवति। ममटः साध्यं लक्षयन् आह। साध्यः पूर्वापरिभूतावयवः क्रियारूपः इत्यत्र पूर्वापरिभूतावयवाः पूर्वापरिभूताः क्रमिकाः अवयवाः एकदेशाः अधिश्रयणादयो अवतारणान्ताः यस्य तथाभूत इत्यर्थः। भर्तृहरिः स्ववाक्यपदीये ग्रन्थे क्रियाम् इत्थं लक्षयति। यावत् सिद्धमसिद्धं वा साध्यत्वेनाभिधीयते आश्रितकर्मरूपत्वात् क्रियेत्यभिधीयते। यथा पचतीति क्रियायां केवलं पाकपरकमेव कार्यं न भवति, प्रत्युत पात्रस्य चुल्लिकातः स्थापनादि कृत्यमपि करणीयं भवति, किन्तु तत्सर्वं पाकक्रिया नाम्नैव अभिधीयते। इदानीं साध्यस्य कथम् उपयोगः संकेतग्रहे क्रियते इति लौकिकव्यवहारेणैव अवबोधयामि। परस्परम् एकनामानौ जनौ स्यातां समानवयसौ चापि तयोः एकतरस्य आह्वानं स्यात् तर्हि तस्यां दशायां द्वयोरेव जनयोः आगमनसम्भावना भवितुमर्हति। अतः साध्यसंयोगेन क्रियारूपेण स केनापि इत्थम् आकार्यते भोजनं पचन्तं रामपदवाच्यो जनः आगच्छेत्। तर्हि एतत् श्रुत्वा रामद्वयस्य उपस्थितित्वादपि स एव रामः आगच्छति यः उक्तक्रियां सम्पादयन् तिष्ठति। अतः साध्यस्य अस्य उपयोगिता सिद्ध्यति। पदार्थस्य प्राणप्रदः। पदार्थस्य प्राणप्रदः परमार्थतः वस्तुधर्म एव। यतो हि सर्वप्रथमं वस्तुधर्मः द्विविधो भवति, सिद्धः साध्यश्चेति नाम्ना। पुनः यः सिद्धो वर्तते तस्यापि द्वौ भेदौ पदार्थस्य प्राणपदः विशेषाधान हेतुश्च। अयमेव पदार्थस्य प्राणपदः जातिरिति नाम्ना व्यपदेशभाक् भवति। प्राणपदः इत्युक्ते प्राणनं प्राणो व्यवहार योग्यता तत्प्रदः तन्निर्वाहकः इत्यर्थः। सर्वगो व्यक्तिवृत्तिः जातिः अयं हि जातिरूपः शब्दार्थः प्राणपदः इत्युच्यते। प्राणं व्यवहार योग्यतां प्रददाति सम्पादयति इति व्युत्पत्तेः। पदस्य अर्थः पदार्थः तस्य पदार्थस्य प्राणपदः। यथा मानवः पदार्थः जातिविशेषः तेन सम्पूर्णोऽपि मानवसमुदायः एकेन पदेन संकीर्त्यते। विशेषाधान हेतुः। विशेषाधान हेतुः अपि
परमार्थतः वस्तुधर्मः एव। पूर्वं वस्तुधर्मो भवद्भिः पठितः, तस्य द्वौ भेदौ सिद्धः साध्यश्च। तयोः प्रथमः सिद्धान्तः भेदः, तस्यापि द्वौ भेदौ पदार्थस्य प्राणपदः विशेषाधानहेतुश्च। तत्र प्रथमस्य भेदस्य स्वरूपं भवद्भिः अधुनैव ज्ञातम्। इदानीं द्वितीयस्य अस्य विशेषाधानहेतोः इति नामकस्य भेदस्य स्वरूपं भवद्भिः ज्ञास्यते। संदर्भम् एनम् उत्थापयन् मम्मटाचार्यो ब्रूते द्वितीयो गुणः शुक्लादीना ही लब्धसत्ताकं वस्तु विशिष्यते, अर्थात विशेषाधान हेतु गुणनाम्नापि व्यपदिश्यते। स च गुणः शुक्लादीना पदेन वाच्यः लब्धसत्ताकं नाम जात्या प्राप्त व्यवहार योग्यताकं वस्तूनां व्यक्ति विशिष्यते, सजातिभ्यो व्यावर्त्यते। केचन आचार्याः जातिगुणयोर्मध्ये पदार्थस्य प्राणपद विशेषाधान हेतुभूतयोः अभेदं स्वीकुर्वन्ति, किन्तु अयम् अभेदः नोचितः। द्वयोर्मध्ये भेदस्तु अवश्यमेव दृश्यते। यद्यपि गोत्वादिना शुक्लादि गुणस्य उपस्थितिः भवत्येव, येन समकालमेव सम्बन्धित्वं दृश्यते, किन्तु गोत्वादौ कदाचित् शुक्लत्वादि गुणस्य सम्बन्धः क्षयतां याति इति कारणात् जातिगुणयोर्भेदः। इत्थं संकेतग्रह व्यक्त्यौ न क्रियते आनन्त व्यभिचाराच्च। प्रत्युत व्यक्तेः यः चतुर्विधोपाधिः वर्तते तत्रैव संकेतग्रह स्वीकरणम् उचितम् इति। इत्थं पदार्थस्य प्राणपदः शब्दः जातिरेव रूपेण वर्तते, विशेषाधान हेतुश्च शब्दः गुणत्वेन रूपेण वर्तते इत्यन्तरं द्वयोः। किन्तु वैशेषिक शास्त्रादौ परमाणुवादीन् शब्दानां गुणशब्दत्वेन व्यवहारः, किन्तु परमार्थतः परमाणुत्वस्य प्राणपदत्वेन जातितया परमाणुवादी शब्दानां च जातिशब्दतया च निरूपणं भवति इति सिद्धान्तः। परमाणुवादीनाम् इत्यत्र आदिपदेन परम महत् शब्द संकेतितः, पारिभाषिकं नाम परिभाषया प्राप्तं। मम्मटस्य आशयः यत् वैशेषिक शास्त्रे परमाणुवादीनामपि गुणमध्ये यः पाठः कृतो वर्तते सः वस्तुतः परिभाषया एव प्राप्तः वर्तते। वस्तुतः परमाणुवादयः शब्दाः जातिशब्दाः एव, किन्तु वैशेषिकनयानुसारेण गुणशब्द व्यवहारो भाक्तः अर्थात् लक्षणया क्रियते इति। अतएव मम्मटोक्त जातित्वस्य वैशेषिकाभिमतगुणत्वेन न विरोधः इति तत्त्वम्। अधुनावधि भवद्भिः पठितं यद् व्यक्तौ संकेतग्रह स्वीकारे आनन्त्यदोषः व्यभिचारदोषश्च उत्पद्यते। अतः व्यक्तौ संकेतग्रहम् अमत्वा व्यक्तेः उपाधिभूतेषु जातिगुणक्रियादिषु एव संकेतग्रहो मंतव्यः। गोत्वजातिः सर्वगो व्यक्तिषु समानैव, अतस्तस्यां संकेतग्रह स्वीकारे एकत्र जातेन संकेतग्रहणेन समस्तानां गो व्यक्तीनां उपस्थितिः भवितुमर्हति। इत्थमेव शुक्लादिगुणः सर्वत्र एक एव, अतः एकवारं जातेन संकेतग्रहेण समस्त शुक्लपदार्थानां बोधः प्राक्तन संकेतग्रहेणैव भवितुमर्हति। पृथक् पृथक् शक्तिग्रहस्य आवश्यकता नास्ति। किन्तु सिद्धान्तेऽस्मिन् इयं शङ्का उपस्थिता भवति यत् संख्ये दुग्धे वस्त्रे च विद्यमानं शुक्लरूपं परस्परं भिन्नं भिन्नं भवति। इत्थमेव ओदनपचनम् इष्टिकापचनम् इत्यादि क्रियासु पाकादिक्रिया अपि भिन्ना भिन्ना भवति। अतः एकस्मिन् स्थाने शुक्लपदस्य संकेतग्रहः नोचितः। यथा भिन्न भिन्न व्यक्तिषु एकतर व्यक्तौ संकेतग्रह स्वीकारे आनन्ददोषाद् विचारदोषश्च आपततः, तथैव शङ्खदुग्धादिषु आश्रित शुक्लादिगुणः एवं च पाकादिक्रियासु परस्परं भेदकारणादपि आनन्दव्यभिचारदोषौ आगन्तुं प्रभवतः। अतः एकत्र संकेतग्रह स्वीकारेण अदोषता नैव भवितुमर्हति। विषयेऽस्मिन् उपस्थितां विसङ्गतिम् आलोक्य आचार्य मम्मटः वक्ति गुणक्रिया यदृच्छानां वस्तुतः एकरूपाणामपि आश्रयभेदात् भेद इव लक्ष्यते, यथैकस्य मुखस्य खड्ग मुकुर तैलाद्यालम्बन भेदात्। मम्मटस्य आशयोऽयं साम्प्रतं भवतां पुरस्तात् स्पष्टीक्रियते। वस्तुतः गुणक्रिया यदृच्छानां सत्त्वे एकरूपेऽपि आश्रयभेदात् यः भेद इव लक्ष्यते सः भेदः वास्तविको नास्ति। कामं गुणक्रिया यदृच्छाः एकरूपाः सन्तोऽपि आश्रयभेदात् भेदवन्तो लक्ष्येरन्, तथापि स एवायं रूपया प्रत्यभिज्ञाय शुक्लादीनाम् ऐक्यसिद्ध्यो भेदप्रतीतिः आश्रय भेदोपाधिकी इत्याकारकं ज्ञानं मनसि स्थितं भवत्येव। यथा एकस्य मुखस्य खड्ग मुकुर तैलादि आलम्बने भिन्न रूपता दृश्यते, अर्थात् यथा कृपाण मुकुर तैलादीनाम् आलम्बनानां प्रतिबिम्बाश्रयाणां भेदात् एकमेव मुखं खड्गो दीर्घं मुकुरे
अणुमहद्रूपं तैले चिक्कणम् इति रीत्या नानाकारत्वेन भासते, तथैव शुक्लादिरेकः एव संख्याद्याश्रयवशात् नानात्वेन स्फुरति इति भावः। एवं गुणादौ संकेतग्रहस्वीकारे आनन्तव्यभिचारदोषयोः उत्पत्तिसम्भावना अपि मन्दायते। भवन्तः तावत् अमुं पाठं पठितवन्तः। वाचकशब्दविमर्शाख्यं सर्वप्रथमं भवन्तः शब्दस्य ये त्रयः प्रकाराः वर्तन्ते, ये च प्रकाराः भवद्भिः पूर्वं पठिताः, वाचकः, लाक्षणिकः, व्यञ्जकश्च इति शब्दस्य प्रकारः भवति। अर्थात् शब्दः त्रिविधः: वाचकः, लाक्षणिकः, व्यञ्जकश्च। पुनश्च अयं यः भेदः वर्तते शब्दानां, तर्हि यः प्रथमः भेदः वर्तते वाचकः, भवन्तः प्रस्तूयमान पाठेन तावत् सर्वप्रथमं मम्मटधिया वाचकस्य स्वरूपं पठितवन्तः। साक्षात् संकेतितं योऽर्थम् अभिधत्ते सः वाचकः। अर्थात् यः शब्दः साक्षात् संकेतितं अर्थं प्रतिपादयति सः शब्दः वाचकः भवति। संकेतितं अर्थम्, अत्र अर्थः कीदृशः? संकेतितः अर्थः। अर्थात् संकेतितम् अर्थं यः शब्दः अभिधत्ते, प्रतिपादयति, प्रकटयति, सः शब्दः वाचकः वर्तते। तर्हि संकेतितः कः? अयं संकेतग्रहो नाम कः इति भवन्तः तावत् प्रस्तूयमान पाठेन जानन्ति। अयं संकेतग्रहः विविधोपायेन जायते। व्यवहारद्वारा अपि संकेतग्रहो जायते इति भवन्तः इतः पूर्वं ज्ञातवन्तः आसन्। इदानीं प्रस्तूयमान पाठेन व्यवहारद्वारा जायमान यः संकेतग्रहः वर्तते, तदतिरिक्तापि ये उपायाः संकेतग्रहस्य वर्तन्ते, तान् उपायान् अपि भवन्तः जानन्ति। अर्थात् संकेतग्रहः सर्वप्रथमं व्याकरणद्वारा जायते, तदनु संकेतग्रहो व्याकरणोपमानात्, उपमानद्वारापि संकेतग्रहो जायते, कोशद्वारापि संकेतग्रहो जायते, आप्तवाक्यद्वारापि संकेतग्रहो जायते, वाक्यशेषद्वारापि संकेतग्रहो जायते, व्याख्याद्वारापि संकेतग्रहो जायते, पुनश्च व्यवहारद्वारापि संकेतग्रहो जायते। व्यवहारद्वारा संकेतग्रहः कथं जायते इति भवन्तः आवापोद्वाप क्रियया ज्ञातवन्तः। यत् कश्चन तावत् उत्तम वृद्धः वर्तते, सः उत्तम वृद्धः मध्यमं वृद्धम् आदिशति अश्वमानय। तत्र कश्चन अबोधः शिशु पदपदार्थरहितः शिशु तिष्ठति, सः न अश्वं जानाति न आनय जानाति। तदा सः मध्यम वृद्धः पितुर्वाक्यश्रवणानन्तरम् अश्वम् आनयति। बालकः सः किमपि पश्यति, किन्तु कस्य पदस्य कः अर्थः सः बालकः ज्ञातुं न प्रभवति। पुनः उत्तम वृद्धः मध्यम वृद्धाय संदिशति यत् लेखनीम् आनय। इदानीं सः मध्यम वृद्धः उत्तम वृद्धस्य वाक्यश्रवणानन्तरं लेखनीम् आनयति, पित्रे च ददाति। तत्रस्थ एव शिशुः इदानीम् आनयपदस्य वारद्वयं श्रवणं कृतवान्। यतोहि पूर्वम् अश्वम् आनय, पश्चाच्च लेखनीम् आनय। अतः तस्य दृढं ज्ञानं मनसि अजायत यत् आनयपदस्य आहरणरूपा क्रिया भवति। यदा एकस्य पदस्य अर्थज्ञाने सः समर्थो अभूत्, तदैव अपरस्यापि पूर्ववर्तिनः पश्चाद्वर्तिनः वापि पदस्यापि अर्थज्ञाने सः सक्षमः जातः। यथा आनयपदस्य वारद्वयम् आवृत्तिर्जाता, अश्वपदस्य जन्तुविशेषे अर्थे संकेतग्रहं करोति। लेखनी इति पदस्य लेखन सहायक सामग्रौ एव संकेतग्रहं करोति। इत्थं संकेतग्रह व्यवहारद्वारा जायते। अयं च संकेतग्रहस्य बहु प्रचलितः उपायः वर्तते। तदनन्तरं भवन्तः सिद्धज्ञातपदस्य संकेतग्रह कथं भवति इत्यपि भवन्तः ज्ञातवन्तः। तदनु तावत् अयं संकेतग्रहः कुत्र कुत्र भवितुमर्हति इति संकेतितश्चतुर्भेदो जात्यादिर्जातिरेव वा। ममटः तावत् बहूनां तावत् भिन्न भिन्न शास्त्राणां मतम् अत्र पर्यालोचयति। सर्वप्रथम जात्यादिः अर्थात् संकेतग्रह केवलं व्यक्तौ संकेतग्रह न जायते। व्यक्तौ संकेतग्रह स्वीकरणेन आनन्त्यव्यभिचारदोषस्य संभावना भवति। अतः व्यक्तौ संकेतग्रह न जायते। यदि व्यक्तौ संकेतग्रह जायते, तदनु आचार्यस्य
महाभाष्यकारस्य मतस्यापि दूषणं भवति। महाभाष्यकारेण मतम् उपस्थापितं वर्तते संकेतग्रहविषयकं यत् गौशुक्लश्चलोडित्थः चतुष्टयी शब्दानां प्रवृत्तिः इत्थं महाभाष्यकारेण तावत् प्रतिपादितं वर्तते। गौशुक्लः चलोडित्थः इति शब्दविभागोऽपि महाभाष्यकारेण स्वीकृतः। तस्य महाभाष्यकारस्य वचनस्यापि तावत्र खण्डनम् अत्र जायते। व्यक्तौ संकेतग्रह स्वीकारे, व्यक्तौ संकेतग्रह स्वीकारे तु दोषः अस्त्येव। अतः व्यक्तेः चतुर्विध उपाधिषु संकेतग्रह कथं जायते इति भवन्तः तावत् जातिशब्दः कः, गुणशब्दः कः, क्रियाशब्दः कः, यदृच्छाशब्दः कः इति जानन्ति। जातिर्नाम यो हि जन्मतः एव सिद्धः धर्मः भवति। यथा मनुष्ये मनुष्यता भवति, मानवे मानवता भवति, पशौ पशुता भवति। तै अयं व्यवहारः जातिपदेन क्रियते। पुनश्च गुणशब्दः शुक्लादि गुणशब्दः वर्तते। क्रियाशब्दः पाकादि क्रियाशब्दः इति पदेन उच्यते। पुनश्च यदृच्छाशब्दः कस्मैचित् बालकाय तत् पितृभिः प्रदत्तो भवति। यथा दित्थः, डवित्थः, चैत्रः, मैत्रः इत्यादि। इमे दित्थ, डवित्थ, चैत्र, मैत्रादयः देवदत्तादयश्च ये शब्दाः वर्तन्ते, तादृशाः शब्दाः ये भवन्ति ते शब्दाः यदृच्छा शब्दाः इति उच्यन्ते। अतः संकेतग्रह व्यक्तेः चतुर्विध उपाधिषु एव भवति इत्येतावता भवद्भिः पाठः पठितः। नमस्कारः।